व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुक्पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृत शौर्यम् इति आमुक्पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य सूत्राणां विषये विचारः चलति। पूर्वदिने राधो हिंसायाम् इति सूत्रं यावत् विचारः सञ्जातः। अद्य तावत् अरणस्त्रिसावनयः मघवा बहुलम् इति सूत्रद्वयमादाय भाष्यकृतव्याख्यानं प्रवर्तते। अनन्तरं यथासमयं यानि यानि सूत्राणि अत्र आगमिष्यन्ति तेषां च व्याख्यानं भवितुमर्हति। अरवणस्त्रसावनयः इति सूत्रविषये किञ्चित् प्रतिपादयति काशिकाकारः। तद्विषये पूर्वं वयं विचारयामः। एतत् सूत्रं कथयति अरवन इत्येतस्य अंगस्य त्रि इति अयम् आदेशः भवति। सुश्चेत् ततः परो न भवति, स च नय उत्तरः न भवति। तात्पर्यं किम्? अर्थात् सुभिन्ने सुप्रत्यये परे अर्वन शब्द से त्रि इति आदेशः भवति। अथ च स च नयः उत्तरो न भवति। यदा अर्वन इत्यत्र नय समासः तर्हि न अर्वन इति अनर्वन इति भवति। अनर्वन इति नय उत्तरम् उत्तरवर्ती अत्र अर्वन शब्दः भवति। तत्रापि त्रि इत्यन्तादेशः न भवति इति सूत्रस्य तात्पर्यम्। यथा अर्वन शब्दात् औ विभक्तौ सत्याम् अर्वन औ इत्यवस्थायाम् अनेन सूत्रेण अर्वन शब्दस्य त्रि इति आदेशः प्राप्नोति। अर्वन इत्येतस्य अङ्गस्य त्रि इत्ययम् आदेशः भवति। फलतः अत्र त्रि इति आदेशः सम्पूर्णस्य अर्वन शब्दस्य प्राप्तः भवति, किन्तु अलोन्त्यस्य इति सूत्रसहकारेण अन्त्यः यः अलनकारः तस्य स्थाने त्रि इति आदेशः भवति। तेन अर्वन्तौ अर्वन्तः अर्वन्तौ अर्वतौ अर्वतः एव रूपेण तत्र एतस्य अर्वन शब्दस्य प्रयोगाः भवन्ति। अर्वता अर्वद्भ्याम् अर्वद्भिः एवं विस्तृत्य वीक्षायां ङी सति अर्वति। एवमेव तत्र अणादिप्रत्यय कृते सति आर्वतम् अर्वतः इदम् आर्वतम् एवं रूपेण तत्र विचारः प्रवर्तितः। अत्र उक्तं वर्तते सुप्रत्ययपरेण भवति। असौ इति किम्? अर्वा अत्रापि प्राप्नुयात्। अतएव अत्र अर्वणस्त्रि असौ अनयः असावनयः इत्युक्तं वर्तते। तेन अत्र अर्वा इति न भवति। एवं अनय इति किम्? अनर्वाणौ अनर्वणः अनर्वाणं वृषभं मन्द्रजिह्वम् अत्रापि न भवति इत्यर्थः। एवमेव अत्र अपरं सूत्रं वर्तते मघवा बहुलम्। मघवन् इत्येतस्य अङ्गस्य बहुलं त्रि इति अयम् आदेशः भवति। कदाचित् भवति कदाचित् न भवति इत्यर्थः। यदा त्रि इति आदेशः भवति तर्हि मघवान् मघवन्तौ मघवन्तः मघवन्तं मघवन्तौ मघवतः
मघवता मघवद्भ्याम मघवद्भ्यः भीः अथवा स्त्रीत्व विवक्षायाम् अत्र वितश्चिति ङीपि सति मघवती अण प्रत्यये तस्येदपि सूत्रेण मघवतः इदं माघवतम् इति भवति। यदा तावत् त्रि इति आदेशः न भवति तदा मघवा मघवानो मघवानः मघवान मघवानो मघोनः मघोना मघवभ्यां मघवभिः इत्यादि स्वरूपम् एतस्य भवति। अतएव उक्तं न च भवति, न च भवति अर्थात् बहुलकात् कदाचित् भवति कदाचित् न भवति इति कृत्वा एतस्य रूपस्य प्रदर्शनम् अत्र काशिकाग्रन्थे कृतं वर्तते। पश्यामस्तावत् वयं भाष्यग्रन्थं भाष्यकारः सूत्रद्वयमादाय अत्र स्वीयं विचारं ग्रन्थे प्रस्तुतवान्। तत्र तावत् प्रथमः प्रश्नः भवति अर्वणस्त्रीमघोनश्च न शिष्यच्छान्दसंहितत् श्लोकवार्तिकमस्ति। अर्थात् अर्वन शब्दस्य मघवन शब्दस्य च त्रि इति आदेशः भवति। सूत्रं भिन्नं भिन्नम् अर्वणस्त्रिशावनय इति सूत्रेण अत्र अर्वन शब्दस्य त्रि इति आदेशः भवति। त्रि इति आदेशः भवति। मघवा मघव इति सूत्रेण मघवन शब्दस्य त्रि इत्यन्तादेशः भवति। अत्र वार्तिककारः कथयति अत्र अर्वणः मघोनश्च यः त्रि इति आदेशः स न शिष्यः अर्थात् न शासितुं योग्यः। कथमिति छान्दसंहितम् अर्थात् अत्र त्रि इत्यादेशस्य विधानस्य अत्र आवश्यकता एव नास्ति। छान्दसंहितम् तच्छान्दसः प्रयोगः छान्दसः वर्तते। तर्हि किं कारणं छान्दसंहितम्? तर्हि छान्दसस्य यः शब्दः तस्यापि तु अन्वाख्यानं भवत्येव। तदा उच्यते अपूर्वतया न भवितुमर्हति। कथं रीत्या भवति तर्हि? उच्यते दृष्टानुविधिच्छन्दसि भवति इति। यथा प्रयोगः वेदे दृष्टः तथैव तत्र प्रकृतिप्रत्यादीनां तथा अनुमानं क्रियते, तथा स्मरणं क्रियते, तेन रूपेण तस्य उत्पादनं क्रियते चेत् तत्र मघोना इति शब्दस्य प्रयोगः वर्तते तर्हि उच्यते अत्र त्रित्यन्तादेशः नास्ति। मघवता इति प्रयोगः दृश्यते तर्हि उच्यते त्रित्यन्तादेशः भवति। तथैव अर्वन् अर्वा अर्वाणौ अर्वाणः अर्वाणम् अर्वाणौ अर्ब्नः इति प्रयोगः तर्हि उच्यते त्रित्यन्तादेशः नास्ति। चेत् अर्वतः अर्वन्तम् अर्वन्तौ अर्वतः इति प्रयोगः वर्तते तर्हि उच्यते अत्र त्रित्यन्तादेशः भवति। अर्थात् छन्दसि प्रयोगं दृष्ट्वैव तत् प्रकृतिप्रत्यादीनां कल्पनं विधाय तस्य व्याख्यानं शब्दस्य व्युत्पादनं क्रियते। अतएव उच्यते दृष्टानुविधिः छन्दसि इति, छन्दसि भवति इति। कैयटोपि एतद्विषये सम्यक् वदति। स च कथयति छन्दसि वनिपौ इति वनिपस्ति मतुच्चेति अर्वन् इत्यत्र। अत्र वनिप्रत्यये कृते सत्यपि अर्वन् इति शब्दः निष्पद्यते, मतुप्रत्यये कृते सत्यपि निष्पद्यते। अत्र मतुप्रत्ययः आहुस्वित वनिप्रत्ययः कः प्रत्ययः इति तद्विषये एव परिकल्पनं कर्तुं शक्यते। तो प्रत्ययरूपद्वयस्य सिद्धत्वात् नार्थः सूत्रद्वयेन, अतः सूत्रद्वयस्य आवश्यकता अत्र नास्ति। तस्य एतस्य सर्वत्र रूपद्वय प्रसंगः अतः दृष्टानुविधिरिति। दृष्टानुविधिश्छन्दसि तस्य किं तात्पर्यम्? अत्र सम्यक्तया व्याख्याति कैयटः। सः कथयति भाषा शब्दा ही नियत विषयाः, अर्थात लौकिक शब्दाः ये सन्ति तेषां विषयः नियतः भवति।
अर्थात येन येन सूत्रेण यत् यत् कार्यं क्रियते तत्तदेव कार्यं तत्र दृष्टं भवति, तद्भिन्नं न दृष्टं भवति। चेत् अर्वन शब्दात् अर्वन इत्यत्र मतु प्रत्ययः कृतः वर्तते भाषायां, तर्हि मतु प्रत्ययः भवेत्, न तु वनि प्रत्ययः। वनि प्रत्ययः कृतः चेत् तर्हि वनि प्रत्ययः सात् न तु मतु प्रत्ययः। अत्र उभयोः प्रत्यययोः अत्र विधानस्य स्थितिः दृश्यते। अतएव अत्र उच्यते मात्रा तत्र भाषा शब्दाः हि नियत विषयाः। किं पुनः छान्दसः। छान्दसात् किं भवति? छान्दसा तथा न भवति। यथा प्रयोगः दृश्यते तथा कल्पनं क्रियते। यदा अत्र अर्वन् इति शब्दस्य व्युत्पत्ति कथं स्यात् इति रीत्या वदति तावत् कैयटः री धातोः यदा विच प्रत्ययः क्रियते, अरति इति अर, री धातोः विच प्रत्ययः, ऋचः तत्र विच प्रत्ययस्य आर्धातुकत्वात् सार्धातुकार्धातुकयोः इत्यनेन अत्र गुणे रेफे अर इत्यवस्थायां विच इत्यस्य सर्वापहार रूपे अर इति भवति। अत्र अर शब्दात् यदा मतु प्रत्ययः क्रियते, अर अस्ति इति, अर अस्ति अस्मिन् यथा अथवा अर अस्ति अस्य, तदा मतु प्रत्यय कृते सति अर्वन् इति शब्दः भवति। तेन मतुपि अर्वन्तौ अर्थात् तत्र अर्वन्तो इति स्यात्, दृच् प्रत्यय अर्वन्तौ अर्वन्तः इति भवति। किन्तु यदा वनि प्रत्ययः क्रियते तर्हि अर्वणः इति भवति। एवं स्वरूपस्य भेद तत्र भिन्नता दृश्यते। एवं मघ शब्दादपि प्रत्ययद्वये यथा विषयं रूपद्वयं सिद्धं भवति। यदा मतु प्रत्ययः तर्हि मघवान् मघवन्तौ मघवन्तः मघवन्तौ मघवन्तौ मघवन्तं मघवन्तौ मघवतः इति भवति। यदा तत्र तावत् वनि प्रत्ययः क्रियते तर्हि मघवान् मघवानौ मघवानः मघवानं मघवानौ मघोनः इति भवति। एवं रूप भिन्नता तत्र दृश्यते। एवं अर्वन् शब्दस्य मघवन् शब्दस्य भाषायां प्रयोगः नास्ति इति पूर्वपक्ष विषये एवं उक्तिः वर्तते कैयटस्य। भाष्यकारः तत्र अग्रे कथयति मतुवन्योर्विधानाच्च, अर्थात् अर्वन् शब्दात् मघ शब्दात् तत्र अर शब्दात् मघ शब्दात् वनि प्रत्ययस्यापि विधानं दृश्यते। अथ च मतु प्रत्ययस्य विधानं दृश्यते। उभयोः विधानं दृश्यते। मतु वन्योर्विधानाच्च, मतु वनि खल्वपि छन्दसि विधीयेते। उभयोः प्रत्यययोः विधानं तत्र भवति अर शब्दात् मघ शब्दात्। कथमिति भवान् वदति? मतु वन्योर्विधानाच्च इति उच्यते छन्दसि उभय दर्शनात्। उभयं खल्वपि छन्दसि दृश्यते। अर्थात् वनि प्रत्ययान्तस्यापि मतु प्रत्ययान्तस्यापि उभयोः प्रयोगः अर्वन् शब्दस्य मघवन् शब्दस्य दृश्यते। इमानि अर्वणः पदानि, अर्वणः इत्यस्य प्रयोगः वर्तते अनर्बाणं वृषभं मन्द्रजिह्वम्। अनर्बाणं वृषभं मन्दजिह्वम्। यतो यत्र न वर्तते अस्माद्धेतोः अत्र त्रिच् तत्र त्रि इत्यन्तादेशः नास्ति। अन्तः अर्वन्तं वृषभं मन्द्रजिह्वम् इति प्रयोगः स्यात्। किन्तु अत्र यतो हि नय समासः वर्तते त्रि इति आदेशः नास्ति इति कृत्वा अनर्बाणं वृषभं मन्द्रजिह्वम् इत्युक्तं वर्तते। अत्र एतस्मिन् विषये कैयट ग्रन्थः नास्ति,
नागेशः वदति उभयं खल्वपि इति तत्र प्रतीकम् आदाय अनर्बाणं वृषभम् इति तु दृष्टान्तार्थम् भगवन् शब्दे सूत्रकृतोऽपि विकल्पस्य इष्टत्वेन अर्वन् शब्द विषयकम् एव उदाहरणदानम् इति बोध्यम्। तात्पर्यमस्ति अस्य अर्थात अनर्बाणं वृषभम् इति केवलं दृष्टान्त प्रदर्शनार्थं न तु तत्र प्रयोग सिद्धि प्रयोग दर्शनार्थं वर्तते। भगवन् शब्दे सूत्रकृतः अपि विकल्पस्य इष्टत्वेन सूत्रकारः अपि तथा तस्य वैकल्पिकं प्रयोगं मन्यते। अस्माद् हेतोः अर्वन् शब्द विषयकमेव उदाहरणम् अत्र दत्तं वर्तते इति प्रतिपादितवान्। तात्पर्यम् एवमेव आयाति यत् भगवन् शब्दस्य अर्वन् शब्दस्य प्रयोगः तावत् छन्दसि एव भवति, लोके न भवति इत्युक्तं वर्तते। यद्यपि भगवन् शब्द विषये अर्वन् शब्द विषये तत्र प्रयोगः भाषायामपि दृश्यते, तर्हि तद्विषये किं करणीयम्? भाष्यकारस्तु कथयति तत्र तथा प्रयोगः न भवति, तर्हि कथमत्र मघवन् इति शब्दस्य अर्वन् इति शब्दस्य लोकेऽपि प्रयोगः दृश्यते, तावत् पूर्वं विचारणीयं वर्तते। एतद्विषये अत्र चिन्तनीयम्। तत्र एतस्मिन् विषये प्रतिपादितं वर्तते यत् षण् नुक्षन् इति उणादिसूत्रे निपातनान् मघवत् मघ शब्दात् यः वतु प्रत्ययः तस्य भाषायामपि प्रयोग सिद्धिः भवति इति सिद्धान्तकौमुद्यां प्रतिपादितम्। तत्र पंक्तिरस्ति तथा च शत्रुक्षन् इति निपातनात् मघ शब्दात् मतुपाच भाषायामपि शब्दद्वय सिद्धिम् आश्रित्य एतत् सूत्रं प्रत्याख्यातम् आखिरी इति वदति। एतद् विषये अत्र भट्टिकारः अत्र प्रतिपादिन् वा हविर्जक्षते निःशङ्को मखेषु मघवानसौ एवं रूपेण तत्र प्रयोगः दृश्यते। तात्पर्यं किमस्ति यत् मतु प्रत्ययान्तस्य प्रयोगः भाषायामपि भवति, अर्वन् शब्दस्यापि मघवन् शब्दस्यापि, किन्तु वनि प्रत्ययान्तस्य प्रयोगः छन्दस्य भवति इत्यर्थः। अतएव अत्र उच्यते छन्दसि वनिपौ इति वनिवन्ते मध्योदात्तं छन्दस्येव अन्तोदात्तं तु लोकेऽपि विशेषः। अर्थात यदा वनि प्रत्ययः तर्हि मध्योदात्तता, यदा मतु प्रत्ययः तर्हि अन्तोदात्तता इत्येव रूपेण विचारः भवति। इत्थं तत्र प्रतिपादितं वर्तते सिद्धान्तकौमुद्याम्। अग्रे तावत् अपरं सूत्रं वर्तते पादः पत् इति सूत्रम्। तद्विषये विचारयामः। पादः पत् इति सूत्रविषये काशिकाकारः वदति पादः इति पादशब्दः लुप्ताकारः गृह्यते। पादः इति पादशब्दः लुप्ताकारः, लुप्तः अकारः यस्य असौ लुप्ताकारः गृह्यते। तदन्तस्य अंगस्य भस्य पत् इति अयम् आदेशः भवति, स च निर्दिश्यमानस्य आदेशः भवन्ति इति पाद शब्दस्यै भवति, न तदन्तस्य सर्वस्य। तात्पर्यं किमस्ति? अर्थात पादः पत् इति शब्देन सूत्रेण पाद शब्दस्य यः पत् इति आदेशः भवति सः केवलं पाद अर्थात दकारांत भागस्यैव भवति, न तु
अकारांत पाद शब्द से भवति तात्पर्य अतः उच्यते पाद शब्दः लुप्ताकारः गृह्यते तदन्तस्य अंगस्य अर्थात पाद शब्दान्तस्य अंगस्य भसंज्ञकस्य पत इति अयम् आदेशः भवति तर्हि सच पत इति आदेशः किं संपूर्णस्य अंगस्य भवति आहिषित निर्दिश्यस्य भवति उच्यते न सच निर्दिश्यमानस्य आदेशः भवन्ति इति पाद शब्दस्यैव भवति न तदन्तस्य सर्वस्य केवलं पाद तत्र सुपाद घटकस्य पाद शब्दस्यैव अत्र पद इति आदेशः भवति तदन्तस्य अर्थात सुपाद इति संपूर्णस्य स्थाने न भवति इत्यर्थः द्विपदः पश्य द्विपदा द्विपदे द्विपदिकां ददाति त्रिपदिकां ददाति वैयाग्रपद्यः एतानि एतस्य उदाहरणानि अत्र प्रदर्शितानि सन्ति एतद् विषये भाष्यग्रन्थ दृष्ट्या वयं विचारयामः भाष्यकारः किं कथयति भाष्यकारः कहते पाद उपधा ह्रस्वत्वम् पाद उपधा ह्रस्वत्वं वक्तव्यम् अर्थात पाद शब्दस्य पत इति आदेशः भवति इति भवान् वदति पादापति सूत्र रीत्या किन्तु पाद शस् इत्यवस्थायां पाद अस् इति भवति अत्र उपधा ह्रस्वे कृते सति अत्र अकारस्य लोपे द्विपदः इति भवत् पश्य इति वक्तुं शक्यते इति कस्यचित् कथनस्य आशयः यतोहि अकारस्य लोपस्तु भवत्येव उपधा ह्रस्वः स्यात् तदा द्विपदः पश्य इति रूपं स्यात् स्वयमेव तत्र पाद इति पद इति आदेशस्य का आवश्यकता इति प्रश्नः तर्हि आदेशे भवितुमर्हति ह्रस्वो वा स्यात् पदादेशो वा स्यात् किमत्र करणीयम् अथवा कुत्र लाघवम् इति विषये भाष्यकारः कथयति सर्व आदेशे हि सर्वादेश प्रसंगः आदेशस्य सर्वादेश प्रसंगः स्यात् अर्थात संपूर्णस्य पादान्त भागस्य अत्र पद इति आदेशः स्यात् तेन पदः पश्य सुपदः पश्यति न भवितुमर्हति सर्वस्य द्विपाच्छब्दस्य पच्छब्दस्य पच्छब्दः आदेशः प्रसज्यते येन विधिस्तदन्तस्य इति रीत्या तदा उच्यते तर्हि पादः उपधा ह्रस्वत्वम् इत्येव वक्तव्यं वा तर्हि वक्तव्यं भाष्यकारः कथयति एवं तु नास्ति भवतः कथनं तर्कसङ्गतं नास्ति कथमिति एका परिभाषा अत्र वर्तते निर्दिश्यमानस्य आदेशाः भवन्ति न वा निर्दिश्यमानस्य आदेशात् ये न वा वक्तव्यं किं कारणं निर्दिश्यमानस्य आदेशाः भवन्ति इति एषा परिभाषा कर्तव्या एषा परिभाषा अत्र करणीया यत् यः निर्दिश्यमानः तस्यैव स्थाने आदेशः भवति पादपति सूत्रे निर्दिश्यमानः पादशब्दः दकारान्तः तस्यैव स्थाने पद इति आदेशः भवति न तु अन्यस्य स्थाने इति प्रतिपादितम् क्व पुनः अत्र विशेषः एषा परिभाषा वा क्रियते उपधा ह्रस्वत्वं वा उच्यते तात्पर्यं किम् एतत् कथनं कथं जातम् यतो हि अस्माकं मुख्यम् उद्देश्यं किं वर्तते तथा भूतस्य शब्दस्य अन्वाख्यानम् तच्चान्वाख्यानम् उपधा ह्रस्वत्वे चेत् सति भवति चेत् तदपि वरम् आयुषित पदादेशे सति भवति तदपि वरम् तर्हि अत्र पादः पदेव इति आदेशः भवतु ह्रस्वं विधाय अत्र तस्य असाधुत्वं नैव चिन्तयन्तु अत्र किं का विनिगमः वर्तते उच्यते तावत् यथा तत्र
विविध कार्य साधक वचनस्य पूर्वं स्वीकृते सति चेत् तेनैव एतस्यापि प्रयोगस्य साधुत्वं भवति चेत् पुनः अन्यः विकल्पः नाङ्गीकर्तव्यः इति रीतिः वर्तते। एषा या परिभाषा निर्दिश्यमानादेशा भवन्ति इति परिभाषा पूर्वे स्वीकृता वर्तते। तेनैव साधुत्व विधानस्य सत्वात् पुनः पादः उभः ह्रस्वत्वम् इत्यादिकम् अपरं वाक्यं नाङ्गीकरणीयम् इति तात्पर्यं वर्तते। अतएव भाष्यकारः कथयति अवश्यमेषा परिभाषा कर्तव्या बहूनि एतस्या परिभाषायाः प्रयोजनानि। निर्दिश्यमानस्यादेशा भवन्ति इति परिभाषायाः विविधानि प्रयोजनानि सन्ति। तेषां प्रयोजनानां सिद्धये एषा परिभाषा तु कर्तव्यैव। अनयैव परिभाषया एतस्य प्रयोगस्य साधुत्वस्य सत्वात् पुनः अन्यस्य वचनस्य परिकल्पनम् अन्याय्यम् इति भगवतः भाष्यकारस्य आशयः। अवश्यमेषा परिभाषा कर्तव्या बहूनि एतस्या परिभाषा प्रयोजनानि। प्रश्नः भवति कानि पुनः तानि प्रयोजनानि सन्ति यदर्थम् एषा परिभाषा क्रियते। अत्र यत् वार्तिकं वर्तते नवा निर्दिश्यमानस्य आदेशात् तत्प्रतीकमादाय कैयटः कथयति यद्यपाद शब्देन तदन्तः समुदायः प्रत्यायते तथापि यः निर्दिश्यते यतः षष्ठी श्रूयते तस्यैव षष्ठी स्थाने योगा इति वचनात् आदेशः न तु प्रतीयमानस्य यद्यपि उच्चार्यमाणस्य आदेशेन सम्बन्धाभावः तथापि अनुकार्यानुकरणयोर्भेदस्य अविवक्षितत्वात् एवं उक्तम्। तत्र यथा अलोन्त्यस्य इति वचनात् रुहः पः इत्युक्ते हकारस्य पकारादेशः भवति। एवं पात् शब्द प्रत्यायित तदन्त समुदायावयवस्य पात् शब्दस्य पदादेशः भवति एवं रूपेण प्रतिपादितं कैयटेन। अग्रे तावत् वार्तिकं वर्तते प्रयोजन तत्र यतोहि परिभाषा विषये प्रयोजनम् अत्र शङ्कितम् आसीत्। कानि पुनः एतस्याः परिभाषायाः प्रयोजनानि। भाष्यकारः कथयति प्रयोजन सुप्तिङ्गादेशेषु शुभादेशेषु तिङ्गादेशेषु प्रयोजनं वर्तते। यथा सुप् कुमार्यां किशोर्यां खट्वायां मालायां तस्यां यस्यां। कुमार्याम् इत्यत्र गेरां नद्यां निभ्या इति सूत्रेण ङीत्यस्थाने आम् इति आदेशः भवति। एवमेव किशोर्याम् इत्यत्र भवति। खट्वायाम् इत्यत्रापि तथैव भवति। अथ च तत्र आडागमोऽपि वर्तते। मालायामपि तथैव आडागमः भवति। याडागमः मालायां याडापः इति सूत्रेण खट्वायां मालायां तस्यां यस्याम् अत्र स्याडागमः भवति। सर्वनाम्नः स्यात् ह्रस्वश्च इति सूत्रेण। तो एवं आड् याट् स्याट्सु कृतेषु षाड् याट् स्याट् कस्य आम् प्राप्नोति। अर्थात् अत्र ज्ञस्थाने आम् इति आदेशः गेरां नद्यां निभ्यः। तत्र यदागमः तद्गुणीभूता तद्ग्रहणेन गृह्यते इति रीत्या आडागमः स्याडागमः याडागमः एते सर्वेपि तत्र आगमाः ङी प्रत्ययम् उद्दिश्य विधीयन्ते। अतः तद्धर्माः तद्ग्रहणेन एतेषामपि तत्र तावत् आड् विशिष्टस्य याड् विशिष्टस्य स्याड् विशिष्टस्य ङेर् ग्रहणं भवति। तेन सर्वस्य स्थाने
अत्र आम् इति आदेशः भवतु। आट् याट् स्याटः क्रियन्ताम् साड् याट् याट् स्याट् कस्य आम् प्राप्नोति तत्र समाधानं भवति। निर्दिश्यमानादेशाः भवन्ति इति न दोषः भवति। निर्दिश्यमानं तत्र केवलं ङि इति एव वर्तते। तस्यैव स्थाने तत्र आम् भवति, न तु आड् विशिष्टस्य स्याड् विशिष्टस्य याड् विशिष्टस्य आवस्थाय ङि स्थाने आम् इति भवति। अत्र प्रश्नः जायते, निर्दिश्यमानादेशाः भवन्ति इति न दोषः भवति इत्युक्त्वा अग्रे प्रश्नः इदमिह सम्प्रदार्यम्। आट् याट् स्याटः क्रियन्ताम् आम् इति, अर्थात् पूर्वम् अत्र आडागमः याडागमः आडागमः भवति तावत् आण्णद्याः इति सूत्र आडागमः भवति। तो आडागमः याडागमः स्याडागमः करणीयः अथवा आम् करणीयः। किं करणीयं? पूर्वं किमत्र कर्तव्यम् उच्यते, परत्वात् आमः विधानं करणीयम्। तदा उच्यते अयि भो, एका परिभाषा वर्तते, परनित्यन्तरङ्गापवादानाम् उत्तरोत्तरबलीयः। परात् नित्यं बलवत्, नित्यात् अंतरंगम बलवत्, अंतरंगात् अपवादः बलवान्, एवं क्रमः वर्तते। अत्र आम् प्रत्ययः परः भवति। आम् प्रत्यय विधातुके सूत्रं सूत्रं परशास्त्रं वर्तते। परत्वात् प्रवाद्य तत्र केवलम् आमः स्थाने आम् इत्येव आदेशः भवति, कश्चन अन्यः न भवति इत्यर्थः। तदा उच्यते नित्या आड् याट् स्याटः कृतेपि आम् प्राप्नुवन्ति अकृतेपि। नित्यात् परात् नित्यं बलवत्, एद अत्र नित्य विधि भवति, आड् विधि याड् विधि स्याड् विधि। अतः अत्र नित्यत्वात् एतेषां विधानं स्यात्, न तु आमः। एतेषां पूर्वं विधानं भवति, अन्यत्र आम् प्रत्ययः स्यात्। तदा उच्यते एवं नास्ति, अर्थात् आट् याट् स्याटः एते नित्याः न वर्तन्ते। कथमिति? अनित्याः एते सन्ति। कथम् अनित्याः भवन्ति? तात्पर्यं भवति कृते आमि, तत्र आमि परे एतेषाम् आगमानां विधानं भवति। अन्यस्य कृते आमि प्राप्नुवन्ति, अन्यस्य अकृते, अर्थात् तत्र आमि कृते अन्यस्य प्राप्नुवन्ति, अकृते अन्यस्य प्राप्नुवन्ति। तो शब्दान्तरस्य प्राप्नुवन् विधिरनित्या भवति। फलतः अत्र आम् इत्यपि अनित्यः, एवं तावत् आट् याट् स्याट् एते आगमः अपि अनित्याः। उभयोः अनित्ययोः सत्वात्, उभयोः अनित्ययोः परत्वात् अत्र आम् भवति। तदा उच्यते इदं तर्हि यस्यै तस्यै आटिकृते सस्याट्कस्य स्मै भावः स्यात्। तदा उच्यते एवमपि न भवितुमर्हति। निर्दिश्यमानस्यादेशाः भवन्ति इत्यत्र न दोषः भवति। निर्दिश्यमानः अंशः केवलं ङे एव वर्तते, तस्यैव स्थाने भवति, न तु अन्यस्य स्थाने। यस्तर्हि निर्दिश्यते तस्य कस्मात् न भवति। यः निर्दिश्यते तस्य कथं न भवति? उच्यते आटा व्यवहितत्वात्। अत्र आडागमस्य व्यवधानं जायते, अस्मात् हेतुः न प्रवर्तते। अग्रे तावत् तिङ् इति उदाहरणं दत्तं वर्तते। तिङ् इत्यस्य उदाहरणं किमस्ति? अरुदिताम्, अरुदितम्, अरुदित।
अरुदिताम् अत्र किमस्ति? अरुदिताम् अरुदिताम् इत्यत्र रुधधातु वर्तते। अत्र तत्र लङ् लकारः। अत्र प्रथम पुरुष द्विवचने तस् आदेश तस्थाने ताम इति आदेश अरुदताम इति भवति। सार्वधातुक संज्ञायां जातायां अत्र रुदादिभ्यः सार्वधातुक इति निरागमे सति अरुदिताम मध्यम पुरुष द्विवचने अरुदितम एवमेव बहुवचने च अरुदित इति रूपं निष्पद्यते। इति कृते सेटकस्य ताम तम तामादेशः प्राप्नुवन्ति इति तत्र चर्चितम्। यतो हि अत्र इडागम रुदादिभ्यः सार्वधातुक इति सूत्रेण तस्थस्थो इति उद्देश्य भवति। तेन यदागमाः तद्गुणीभूता तद्गुणेन गृह्यन्ते इति रीत्या अत्र इड विशिष्टस्य ईथस् ईथस् ईथ एतेषां स्थाने क्रमशः ताम तम त इति आदेशाः स्युः इति प्रश्नः। समाधानं भवति निर्देश्यमानस्य आदेशाः भवन्ति इति न दोषो भवति। निर्देश्यमानत्वेन तत्र तस् इति तस्थस्थ विपाम ताम तम ताम तस्थस्थ विपाम एते निर्दिष्टाः सन्ति। निर्देश्यमानस्य आदेशाः भवन्ति इति रीत्या तस् इत्यस्यैव स्थाने अत्र ताम इति थस् इति स्थाने तस् इति तम इति थ इति स्थाने त इति आदेशः भवति इति तात्पर्यम् इति प्रयोजनम् एतस्य परिभाषा अत्रापि सिद्ध्यति। अत्रापि तथैव प्रश्नः भवति इदम् हि सम्प्रदार्यम् इट् क्रियताम् ताम् तम् ताम इति किमत्र कर्तव्यम्? तत्रापि तथैव उच्यते परत्वातिडागमः अन्तरङ्गास्ताम् तम् तामः। फलतः अत्र पूर्वम् इडागमः परत्वादिडागमः अन्तरङ्गास्ताम् तमादयः ताम् तमादयः इति पूर्वं भवन्ति अनन्तरम् इडागमः भवन्ति। इदं तर्हि क्रियास्तां क्रियास्तं क्रियास्त क्रियासम् अत्र आशिष्लिङ्गकारे यदा आशुड् भवति याशुड् प्रत्ययः भवति स याटुकस्य तां तं तामः इति प्राप्नुवन्ति। अत्रापि उच्यते निर्देश्यमानस्य आदेशवंशे अत्र दोषः न भवति इत्यर्थः। तो इत्थम् अत्र प्रयोजनं दर्शितम् एतस्याः परिभाषायाः। अग्रे तावत् वार्तिक ग्रन्थः वर्तते लब्भावे च प्रयोजनम् एतस्याः परिभाषा वर्तते। प्रकृत्य प्रहृत्य क्वान्तस्य ल्यप् प्राप्नोति। समासेन पूर्वे तो ल्यप् इति सूत्रेण अत्र प्रत्ययग्रहणे प्रत्ययान्तस्यैव ग्रहणम् इति रीत्या त्वाग्रहणे त्वप्रत्ययान्तस्य ग्रहणं प्राप्नुयात्। फलतः अत्र क्यप् इति आदेशः न केवलं उक्त इति स्थाने अपि त्वान्तस्य प्रकृत्वा इति अंशस्य अथवा कृत्वा इत्यंशस्य स्थाने अत्र भवेत्, किन्तु न भवति। कथमिति? निर्देश्यमानादेशाः भवन्ति इति परिभाषया। तेन केवलं क्त्वा इत्यस्य स्थाने एव लेप् प्रत्ययः भवति, न तु कृत्वा इत्यस्य स्थाने अथवा प्रकृत्वा इत्यस्य स्थाने। एवं रूपेण एतादृशं प्रयोजनम् अत्रापि दर्शितम्।
त्रिचतुर्युष्मदस्मत्यदादि विकारेषु च प्रयोजनम्। अत्रापि एतस्याः परिभाषा प्रयोजनं भवति। त्रिशब्दे चतुर्शब्दे युष्मद् अस्मद् एवं त्यदादि विकारेषु सर्वत्र यदा अत्र अतितिस्रः अति च तस्रः त्रिसि च तस्रि त्रिचतुर् स्त्रियां तिस्रि चतुर्सि अत्र अतितिस् चतुर् अति त्रि इत्यस्य स्थाने अत्र प्राप्त भवति एवं अति चतुर् इत्यस्य स्थाने चतस्रि इत्यादेशः प्राप्नोति। तो त्रिचतुरन्तस्य त्रिचतस्रि भाव प्राप्नोति कि दृश्यमानस्य आदेशः भवति इत्यरीत्या दोषः न भवति। केवलं त्रि इत्यस्थाने केवलं चतुर् इत्यस्य स्थाने एव त्रिसि चतसि इत्यादेशः भवति। एवमेव युष्मद् अस्मद् अतियूयम् अतिवयम्। अत्र युष्मत् युष्मान् अतिक्रान्तः अतियूयम् अस्मान् अतिक्रान्तः अतिवयम्। अत्र यूय वय आदेशौ प्राप्नुवतः तर्हि अति युष्मत् अति अस्मद् इत्यस्य अनयोः स्थाने युवयोः प्राप्नुतः। निर्देशमानस्य आदेशः भवन्ति रीत्या केवलं युष्मत् शब्दस्य केवल अस्मत् शब्दस्यैव स्थाने यू वय इति आदेशो भवतः न तु अति युष्मत् अति अस्मत् इत्यस्य स्थाने। एवं तदादि विषये अपि वर्तते। तदादि विकारः अतिस्यः उत्तमस्यः अत्यसौ उत्तमासौ तदानन्द तदादि विकारः प्राप्नुवन्ति। अतिस्यः तम अतिक्रांत त्यम अतिक्रान्तः इति अतिस्यः त्यत्यद् इत्यत्र त्यम इत्यत् इति शब्दः। अत्र अतिथ्यो इत्यत्र अत्र तदादिनः इति आत्वादिकृते सत्य अतिथ्यः भवति। तदोषानामन्त्याव इति सूत्रेणस्य इति आदेशे अतिस्यः भवति। अत्र तदाद्यन्तस्य तदाद्विकारः प्राप्नुवन्ति। तदाद्विकारः तदादिनामः इति सूत्रेण अत्र यः आकारः भवति। तदर्थम् अत्र उच्यते एवं किमन्तस्य कादेशः प्राप्नोति किमः कः इति सोऽपि अति इति विशिष्टस्य किम शब्दस्य स्थाने न प्राप्नुयाते तदर्थम् अत्र निर्देशवारदेशाः भवन्ति इति परिभाषा अत्र अंगीक्रियते। एवं परमकः प्राप्त तथैव अग्रे तावत् उदस्थः स्तम्भोः पूर्वत्वे प्रयोजनम्। उदस्थाताम् अटिकृते साटकस्य पूर्वसवर्णः प्राप्नोति उदास्ता स्तम्भोः पूर्वस्य इति सूत्रेण। किन्तु अत्र दोषः न भवति। निर्देशमानादेशाः भवन्ति इति परिभाषया सः दोषः वार्यते। तत्रुच्यते यस्तर्हि दृश्यते तस्य कस्मान् न भवति। यः निर्दिष्टः तस्य स्थाने तु भवितव्यम्। कथं तत्र न भवति। उच्यते अटाव्यवहितत्वात्। तत्र व्यवधानसत्त्वं न भवति। तर्हि एषा परिभाषा कर्तव्या अथवा न कर्तव्या। उच्यते न कर्तव्या। उक्तं षष्ठी स्थान योग इत्येतस्य योगस्य वचने प्रयोजनम्। एतस्य वचनस्य प्रयोजनम् अधिकं वर्तते। किं षष्ठ्यन्तं स्थानेन यथा युज्यते यदा षष्ठी उच्चरिता तत्रापि षष्ठ्यन्तं स्थानेन युज्यते। स्थानेन युज्यते स्थानेन गृह्यते इत्यर्थः। यथा षष्ठी उच्चरिता यथा नाम यस्मात् प्रातिपदिकात् षष्ठी विभक्तेः विधानं जातं तस्य ग्रहणं भवति। अग्रे तावत् अपरं सूत्रं वर्तते वाह ऊठ इति सूत्रमस्ति। वाह ऊठ इति सूत्रविषये तावत् काशिकाकारः प्रतिपादयति। वाह इत्येव मन्तस्य भस्य ऊठ इत्येतत् संप्रसारणं भवति। अर्थात भ संज्ञकस्य वाह एवं यह वर्तते इत्येवम् अन्तस्य वाह भस्य भसनाम भसंज्ञकस्य ऊठ इत्येतत् संप्रसारणं भवति। ऊठ इति संप्रसारणं तत्र विधीयते। तेन वह घटकः यण भवति वा इति तस्य स्थाने ऊठ इति संप्रसारणं जायते।
तेन संप्रसारणात् च इति सूत्रेण पूर्वरूपे सति अत्र पृष्ठ ऊह इति रूपं जायते। अनन्तरम् एते धत्युष इति सूत्रेण वृद्धौ सत्यां पृष्ठौहा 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 पृष्ठौहे दित्यौहा दित्यौहा दित्यौहे एवं रूपेण एते प्रयोगाः तत्र साहित्याः सन्ति। एते धत्युषु इति सूत्रेण वृद्धि तत्पूर्वमुक्तमस्माभिः। अग्रे तावत् अत्रैव काशिकाकारः भवति किमर्थम् ऊठ उत्क्रियते। अत्र ऊठ विधानस्य का आवश्यकता उच्यते संप्रसारणे एव कृते गुणे च वृद्धिरेति वृद्धौ सत्यां रूपं सिद्धं स्यादेव पृष्ठौ इति। किमर्थम् अत्र क्रियते उच्यते अनकारान्ते चोपपदे बहिर्णिः न दृश्यते। अनकारान्ते अनकारान्ते चोपपदे अनकारान्ते उपपदे सति वह धातोः णि प्रत्ययस्य विधानं न दृश्यते इति ज्ञापनार्थं तेन इति ज्ञापयति आचार्य भवति एषा परिभाषा सिद्धं बहिरङ्गमन्तरङ्गे सत्यां हि तस्यां हि सत्यां बहिरङ्गस्य संप्रसारणस्य सिद्धत्वात् अन्तरङ्गः गुणः न भवति इति कृत्वा अत्र वृद्धिविधानाय ऊठ इत्येव तत्र संप्रसारणं भवति न तु केवलं ऊठ इति इत्येवं तत्र काशिकाग्रन्थे प्रतिपादितं वर्तते। पश्यामस्तावत् वयम् एतस्य सूत्रस्य भाष्यग्रन्थः। भाष्यकारः कथयति ऊठादिः कस्मान्न भवति उच्यते आदिष्टिद्भवति इत्यादिः प्राप्नोति। संप्रसारणम् इत्यनेन यणः स्थाने क्रियते। ऊठ इति आदेशः न भवति इत्यर्थः। ऊठ इति आदेशः कस्मान्न भवति उतरे आदि तत्र आति इदिष्टवद् भव आदिष्टित् भवति इत्यादि प्राप्नोति। अर्थात अत्र छोषूडनासिके इत्यत्र ठित्वं प्रतिपाद्य तथापि यथा श्रुतं गृहीत्वा अत्र एवं पूतः प्रश्नः संजातः। उच्यते संप्रसारण वित्तेन णस्थाने क्रियते। संप्रसारण यज्ञः संप्रसारण वितिरीत्या अत्र णस्थाने एव संप्रसारणं भवति अन्यत्र न भवति। अतएव इत्थम् उच्यते। अत्र तावत् प्रतिपादयति कैयटः वाक्यस्य वायुवर्णस्य वा संप्रसारण संज्ञायां विज्ञायमानानां यणस्थाने एव ऊठ भवति। यथ अथ यण आदिः ऊठ कस्मान्न भवति संप्रसारण प्रदेशान्तरेषु यणः इति स्थानषष्ठ्याश्रयणात् इहापि स्थानषष्ठ्येव उक्ताय यथोक्तं सप्तादशादेशाः स्थानयोगत्वं प्रयोजयन्ति इति तत्र प्रतिपादितं वर्तते। इत्थं कैयटोऽपि चिन्तितवान्। अग्रे तावत् तत्र विचारः प्रवर्तते वाह ऊढ वचनानर्थक्यं संप्रसारणे कृतत्वात्। अत्र ऊठ इति करणस्य आवश्यकता नास्ति। वाह वाहः इत्येव सूत्रं भवति। अत्र संप्रसारण सर्ववृत्तिः संप्रसारणपदस्य आयाति वाह संप्रसारणं भवति एवं कथनीयं। कथम् ऊठ इति क्रियते वाह ऊठ वचनम् अनर्थकं किं कारणं संप्रसारणेन कृतत्वात्। संप्रसारणं स्यात् संप्रसारणैव सिद्धं कारूप सिद्ध स्यात् प्रौष्ठवः इति। तदा कथं स्यात् गुणः प्रत्ययलक्षणतः तत् गुणः प्रत्ययलक्षणेन तत्र गुणः भविष्यति। तथा पृष्ठं वहति इति पृष्ठवाट्। अत्र वहिर्णिः इति सूत्रेण अत्र णि प्रत्ययः सर्वापहार लोपः भवति। येन वृद्ध्यर्थम् यदि णिति प्रत्यये परे इत्युक्ते लुप्तस्य णि प्रत्ययस्य प्रत्ययलोप प्रत्ययलक्षणम् आदाय अत्र वृद्धि भवितुमर्हति। प्रत्ययलक्षणेन गुणो भविष्यति। एज लक्षणा वृद्धि एज लक्षणा वृद्धिर्भविष्यति। अत्र एज लक्षणा वृद्धिर्नाम एते धत्योष्सु इति सूत्रेण एवं सिद्धेत्
एवं तर्हि सिद्धे सति यद्वाह ऊठम शास्ति तद्ज्ञापयति आचार्य भवत्येषा परिभाषा असिद्धं बहिरंगमंतरंग मंतरंग लक्षण इति। प्रश्नः भवति एतस्य परिभाषायाः ज्ञापने प्रयोजनं किं वर्तते? का पचावेदं पचामेदं पचाव इदं पचाम इदम् अत्र असिद्धत्वात् सिद्धत्वात् बहिरंग लक्षणस्य गुणस्य अंतरंग लक्षणम् अत्र एत्वमेव भवति न तु अन्यत्। इत्थं सम्यक्तया एतस्य प्रतिपादनम् अत्र भगवता भाष्यकारेण विहितम्। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।